अथ श्री आञ्जनीयं द्वादशनामस्तोत्र हनुमाञ्जनासूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुणसकः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणः प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्रकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमाञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कवीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः तस्य मृत्यो भयं नास्ति सर्वत्र विजयी भवेत् हनुमाञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्यो नास्ति सर्वत्र विजयी भवेत् हनुमाञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्योभयं नास्ति सर्वत्र विजयी भवेत् हनुमाञ्जनासूनुः वायुपुत्रो महाबलः रामेश्च फल्गुणसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः ತಸ್ಯ ಮೃತ್ಯೋ ಭಯಂ ನಾಸ್ತಿ ವಿಜಯೀ ಭೇತ್ ಆಂಜನೇಯ ದ್ವಾದಶ ನಾಮ ಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ಈ ಶ್ಲೋಕದಲ್ಲಿ ಆಂಜನೇಯನ ಹನ್ನೆರಡು ಪವರ್ಫುಲ್ ನಾಮಗಳು ಇದೆ ಅಂದರೆ ಹೆಸರುಗಳು ಇವೆ ಇದನ್ನು ನಿತ್ಯ ಪಠಿಸಿದರೆ ನಿಮಗೆ ಯಾವುದೇ ಥರ ಕಂಟಕಗಳು ಬಾಧಿಸುವುದಿಲ್ಲ ನೀವು ಹೊರಗಡೆ ಅಂದರೆ ಯಾತ್ರೆ ಕೆಲಸ ಪ್ರವಾಸ ಈ ಥರ ನೀವು ಹೊರಗಡೆ ಹೋಗುವಾಗ ಇದನ್ನು ಒಂದು ಐದು ಸಲ ಅಥವಾ ಮೂರು ಸಲ ಹೇಳಿದರೂ ನಿಮ್ಮ ಯಾವುದೇ ಕಂಟಕಗಳು ಬಾಧಿಸುವುದಿಲ್ಲ ಈ ಶ್ಲೋಕವನ್ನು ನಿತ್ಯ ಪಠಿಸಿ ಅಥವಾ ಕೇಳಿ ನಿಮ್ಮ ಕಷ್ಟಗಳನ್ನು ನಿವಾರಿಸಿಕೊಳ್ಳಿ ಧನ್ಯವಾದ ಈ ಶ್ಲೋಕವನ್ನು ಡಿಸ್ಕ್ರಿಪ್ಷನ್ ಬಾಕ್ಸಲ್ಲಿ ಹಾಕಿರುತ್ತೇನೆ ನೋಡಿ